ऋषय ऊचुः कथं संकल्पसिद्धिः स्यात् वेदव्यासकलौ युगे धर्मार्थकाममोक्षाणां साधनं किमुदाहृतम्। व्यास उवाच शृण्वन्तो ऋषयः सर्वे शीघ्रं संकल्पसाधनं सकृदुच्चारमात्रेण भोगमोक्षप्रदायकम्। गौरीशृङ्गे हिमवतः कल्पवृक्षोपशोभितम् दीप्ते दिव्यमहारत्न हेममण्डपमध्यगम् रत्नसिंहासनासीनं प्रसन्नं परमेश्वरम् मन्दस्मितमुखाम्भोजं शङ्करं प्राह पार्वती। श्रीदेव्युवाच देवदेव महादेव लोकशङ्कर शङ्कर मन्त्रजालानि सर्वाणि यन्त्रजालानि कृत्स्नशः तन्त्रजालान्यनेकानि मया तत्त्वश्रुतानि वै इदानीं द्रष्टुमिच्छामि विशेषेण महीतलम् इत्युदीरितमाकर्ण्य पार्वत्या परमेश्वरः करेणामृत्य सन्तोषात् पार्वतीं प्रत्यभाषत। मयेदानीं त्वया सार्धं वृषमारोह्य गम्यते इत्युक्त्वा वृषमारोह्य पार्वत्या सह शङ्करः ययौ भूमण्डलं द्रष्टुं गौर्याश्चित्राणि दर्शयन् क्वचिद् विन्ध्याचलप्रान्ते महारण्ये सुदुर्गमे तत्र व्याहर्तुमायान्तं भिल्लं परशुधारिणं बध्यमानं महाव्याघ्रं नखदं श्राभिरावृतम् अतीव चित्रचारित्र्यं वज्रकाय समायुतम् अप्रयत्नवनाय समखिन्नं सुखमास्थितम् पलायन्तं मृगं पश्चाद्व्याघ्रो भीत्या पलायितः एतदाश्चर्यमालोक्य पार्वती प्राह शङ्करम्। श्रीपार्वत्युवाच किमाश्चर्यम् अग्रे शम्भो निरीक्ष्यताम् इत्युक्तः सततः शम्भो दृष्ट्या प्राह पुराणवित्। श्रीशङ्कर उवाच गौरी वक्ष्यामि ते चित्रमवाङ्मानसगोचरम् अदृष्टपूर्वमस्माभिर्नास्ति किञ्चिन्न कुत्रचित् मया सम्यक् समासेन वक्ष्यते शृणु पार्वती अयं दूरश्रवानामाभिल्लः परमधार्मिकः समित्कुशप्रसूनानि कन्दमूलफलादिकं प्रत्यहं विपिनं गत्वा समादाय प्रयासतः प्रिये पूर्वं मुनीन्द्रेभ्यः प्रयच्छति न वाञ्छति तेऽपि तस्मिन्नपि दया कुर्वते सर्वमौनिनः दलादनो महायोगी वसन्नेव निजाश्रमे कदाचिदस्मरत् सिद्धं दत्तात्रेयं दिगम्बरम् दत्तात्रेयस्मतृगामी चेतिहासं परीक्षितुं तत्क्षणात् सोऽपि योगीन्द्रो दत्तात्रेय समुत्थितः तं दृष्ट्वाश्चर्यतोषाभ्या दलादनमहामुनिः सम्पूज्याग्रे निषेदं तं दत्तात्रेयमुवाच तम् मयोपहूतः सम्प्राप्तो दत्तात्रेयमहामुने स्मतृगामी त्वमित्येतत् किं वदन्तीं परीक्षितुम् मयाद्य संस्मृतोऽसि त्वमपराधं क्षमस्व मे दत्तात्रेयो मुनिं प्राह मम प्रकृतिरीदृशी अभक्त्या वा सुभक्त्या वा यस्मरेन्नामनन्यधेः तदानीं तमुपागम्य ददामि तदभीप्सितम् दत्तात्रेयो मुनिं प्राह दलादनमुनीश्वरम् युधिष्ठं तत्वृणीष्वत्वं यत्प्राप्तोऽहं त्वया स्मृतः दत्तात्रेयं मुनिं प्राह मया किमपि नोच्यते त्वच्चित्ते यत्स्थितं तन्मे प्रयच्छ मुनिपुङ्गव। श्रीदत्तात्रेय उवाच ममास्ति वज्रकवचं गृहाणीत्यवदन् मुनिं तथेत्यङ्गीकृतवते दलादमुनये मुनिः स्ववज्रकवचं प्राह ऋषिच्छन्दः पुरःसरं न्यासं ध्यानं फलं तत्र प्रयोजनमशेषतः।
अस्य श्रीदत्तात्रेयवज्रकवच स्तोत्रमन्त्रस्य किरातरूपी महारुद्रऋषिः अनुष्ठुप् छन्दः। श्रीदत्तात्रेयो देवता द्रां बीजम् आं शक्तिः क्रां कीलकम् ॐ आत्मने नमः। ॐ ह्रीं मनसे नमः। ॐ आं ह्रीं श्रीं सौः। ॐ क्लां क्लीं क्लूं क्लैं क्लौं क्लः। श्रीदत्तात्रेय प्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः ॐ ह्रां अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनीभ्यां नमः। ॐ ह्रूं मध्यमाभ्यां नमः। ॐ ह्रैं अनामिकाभ्यां नमः। ॐ ह्रौं कनिष्ठिकाभ्यां नमः। ॐ ह्र करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः ॐ ह्रां हृदयाय नमः। ॐ ह्रीं शिरसे स्वाहा। ॐ ह्रूं शिखायै वषट्। ॐ ह्रैं कवचाय हुम्। ॐ ह्रौं नेत्रत्रयाय वौषट्। ॐ ह्रः अस्त्राय फट्। ॐ भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् जगदङ्कुरकन्दाय सच्चिदानन्दमूर्तये दत्तात्रेयाय योगीन्द्राचन्द्राय परमात्मने। कदा योगी कदा भोगी कदा नज्ञः पिशाचवत् दत्तात्रेयो हरिः साक्षात् भुक्तिमुक्तिप्रदायकः। वाराणसीपुरस्नायी कोल्हापुरजपादरः महुरीपुरभीक्षासी सत्यसायी दिगम्बरः। वैडूर्यसदृशस्फूर्तिश्चलत् किञ्चित् जटाधरः। स्निग्धधावल्ययुक्ताक्षोऽत्यन्तनीलकनीनिकः। भ्रूवक्षश्मश्रुनीलाङ्क शशाङ्कः सदृशाननः। हासनिश्चितनिहार कण्ठनिश्चितकम्बुकः। मांसलांसो दीर्घबाहु पाणिनिश्चितपल्लवः। विशालपीनवक्षाश्च ताम्रपाणिर्दलोदरः। पृथुलश्रोणिललितो विशालजघनस्थलः। रम्भास्तम्भोपमानोरुजानुपूर्वैकजङ्घकः। गूढगुल्फः कूर्मपृष्ठो लसत्पादोपरिस्थलः। रक्तारविन्दसदृशरमणीयपदाधरः। चर्माम्बरधरो योगी स्मतृगामी क्षणे क्षणे। ज्ञानोपदेशनिरतो विपद्धरणदीक्षितः। सिद्धासनसमासीन ऋजुकायो हसन्मुखः। वामहस्तेन वरदो दक्षिणेनाभयङ्करः। बालोन्मत्तपिशाचेभिः क्वचिद्युक्तः परीक्षितः। त्यागी भोगी महायोगी नित्यानन्दो निरञ्जनः। सर्वरूपी सर्वदाता सर्वगः सर्वकामदः। भस्मोद्धूलितसर्वाङ्गो महापातकनाशनः। भुक्तिप्रदो मुक्तिदाता जीवन्मुक्तो न संशयः। एवं ध्यात्वानन्यचित्तो मद्वज्रकवचं पठेत्। मामेव पश्यन् सर्वत्र समयासः सञ्चरेत्। दिगम्बरं भस्मसुगन्धलेपनं चक्रं त्रिशूलं डमरुं गदायुधं। पद्मासनं योगिमुनीन्द्रवन्दितं दत्तेति नाम स्मरणेन नित्यम्। अथ वज्रकवचम् दत्तात्रेयः शिरः पातु सहस्राब्जेषु संस्थितः। भालं पात्वानसूयेयश्चन्द्रमण्डलमध्यगः। कोचं मनोमयः पातु हंसं द्विदलपद्मभोः। ज्योतिरूपोक्षिणी पातु पातु सिद्धात्मकश्रुति। नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः। जिह्वां वेदात्मकः पातु दन्तोष्ठौ पातु धार्मिकः। कपोलावत्रिभुः पातु पात्वशेषं ममात्मवित्। स्वरात्मा षोडशाराब्जस्थितस्त्वात्मावतात्कलम्। स्कन्धौ चन्द्रानुजः पातु भुजौ पातु कृतादिभूः। चत्रुणी शत्रुजित् पातु पातु वक्षस्थलं हरिः। कादिठान्तद्वादशार पद्मगो मरुदात्मकः। योगेश्वरेश्वरः पातु हृदयं हृदयस्थितः। पार्श्वे हरिः पार्श्ववर्ते पातु पार्श्वस्थितस्मृतः। हठयोगादियोगज्ञः कुक्षिं पातु कृपानिधिः। डकारादि फकारान्त दशारसरसीरुहे। नाभिस्थले वर्तमानो नाभिं मज्ञात्मकोऽवतु।
वह्नितत्त्वमयो योगी रक्षतान्मणिपूरकम् कटिस्थ ब्रह्माण्ड वासुदेवात्मकोऽवतु वकारादिलकारान्ता षट्पत्राम्बुजबोधकः जलतत्त्वमयो योगी स्वाधिष्ठानं ममावतु सिद्धासन समासीन ऊरो सिद्धेश्वरोऽवतु वादिशान्त चतुष्पत्र सरोरुह निबोधकः मूलाधारं महीरूपो रक्षताद्वीर्यनिग्रहे पृष्ठं च सर्वतः पातु जानुन्यस्तकराम्बुजः जङ्घे पात्ववधूतेन्द्र पात्वङ्घ्रीतीर्थपावनः सर्वाङ्गं पातु सर्वात्मा रोमाण्यवतु केशवः चर्माम्बरः पातु रक्तं भक्तिप्रियोऽवतु मांसं मांसकरः पातु मज्जात्मकोऽवतु अस्थिनिस्थिरधिः मेधा प्रपालयेत् शुक्रं सुखकरः पातु चित्तं पातु दृढाकृतिः मनोबुद्धिमहङ्कारं ऋषिकेशात्मकोऽवतु कर्मेन्द्रियाणि पात्वेश पातु ज्ञानेन्द्रियाण्यजः बन्धोन्बन्धोत्तमः पायाच्छत्रुभ्यः पातु शत्रुचित् गृहरामधनक्षेत्र पुत्रादीन् शङ्करोऽवतु भार्यां प्रकृतिवित् पातु पश्वादीन् पातु साङ्गभृत् प्राणान् पातु प्रधानज्ञो भक्ष्यादीन् पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपति पातु भूतिं भूतेश्वरो मम प्राच्यां विषहरः पातु पात्वाज्ञेयां मखात्मकः यां धर्मात्मकः पातु नैऋत्यां सर्ववैरिहृत् वराहः पातु वारुण्यां वायव्यां प्राणदोऽवतु कौबेर्यां धनदः पातु पात्वैशान्यां महागुरुः ऊर्ध्वं पातु महासिद्धः पात्वधस्ताज्जटाधरः रक्षाहीनं तु यत्स्थानं रक्षत्वादिमुनीश्वरः करन्यासः ॐ द्रां अङ्गुष्ठाभ्यां नमः ॐ ह्रीं तज्जनीभ्यां नमः ॐ ह्रूं मध्यमाभ्यां नमः ॐ ह्रैं अनामिकाभ्यां नमः ॐ ह्रौं कनिष्ठिकाभ्यां नमः ॐ ह्रः करतलकरपृष्ठाभ्यां नमः हृदयादिन्यासः ॐ ह्रां हृदयाय नमः ॐ ह्रीं शिरसे स्वाहा ॐ ह्रूं शिखायै वषट् ॐ ह्रैं कवचाय हुम् ॐ ह्रौं नेत्रत्रयाय वौषट् ॐ ह्रः अस्त्राय फट् ॐ भूर्भुवः सुवरोमिति दिग्विमोकः एवं शिवेन कथितं हिमवत्सुतायै प्रोक्तं दलादमुनये त्रिसुतेन पूर्वम् यः कोऽपि वच्च कवचं पठति हलोके दत्तोपमश्चरति योगिवरश्चिरायुः इति श्रीरुद्रयामले हिमवत्खण्डे उमामहेश्वरसंवादे श्रीदत्तात्रेयवज्रकवचस्तोत्रम्।